हरि ओम श्री सूक्तम् श्री गुरुभ्यो नमः। ओम हिरण्यवर्णामिति पंचदशर्चस्य सूक्तस्य आनन्दकरदमचित्क्लितिन्दिरा सुतारिषयः श्रीरगनिश्च देवता सूक्तेऽस्मिन्नाद्यातिष्ठोऽनुष्टुभः कांसोऽस्मीति चतुर्थे बृहति चन्द्रां प्रभासाम् आदित्यवर्णे इति पञ्चमी षष्ठो त्रिष्टुभो ततोऽष्टावनुष्टुभः ताम आवह इति पञ्चदशी प्रसतारपङ्क्तिश्छन्दसका इति नानाछन्दांसि हिरण्यवर्णामिति बीजं कांसोऽस्मितामिति शक्तिः ताम आवह जातवेद इति कीलकम् श्रीमहालक्ष्मी प्रीत्यर्थे पाठे विनियोगः अथ ध्यानम्। ॐ अरुणकमलसंस्था तद्रजः पुञ्जवर्णा करकमलधृतेष्टा भीतियुगमाम्बुजा च मणिमुकुटविचित्रालङ्कृता कल्पजालै सकलभुवनमाता सन्ततं श्रीप्रियै नमः। हरिः ओं श्रीगुरुभ्यो नमः। ॐ हिरण्यवर्णां वरणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावः ताम् आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं विन्देयं गामस्वं पुरुषानहम् अस्य पूर्वां व्रतमध्यां हस्तिनादप्रमोदिनीं श्रियं देवीमुपह्वये श्रीर्मा देवी जुषतां कांसोऽस्मितां हिरण्यप्राकारां माद्रां ज्वलन्तीं तृप्तां तर्पयन्तीं पदमे स्थितां पद्मवर्णां तामिहोपह्वये श्रियं चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मनीं शरणमहं प्रपद्ये अलक्ष्मीर्मे नश्यतां त्वां वृणे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोत बिल्वः तस्य फलानि तपसानुदन्तो मायान्तरायाश्च बाह्या अलक्ष्मीम् उपैतु मां देवसखा कीर्तिश्च मणिनाशः प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिमृद्धिं ददातु मे क्षुत्पिपाशामलां ज्येष्ठां लक्ष्मीं नाशयाम्यहम् अभूतिमसमृद्धिं च सर्वां निर्णुद मे गृहात् गन्धद्वारां दुरादर्शां नित्यपुष्टां करीषिणीं ईश्वरीं सर्वभूतानां तामिहोपह्वये श्रियं मनसः काममाकूतिं वाचा सत्यमसीमहि पशूनां रूपमन्यस्य मयि श्रेश्रयतां यशः कर्दमेन प्रजा भूता मयि सम्भव कर्दमा श्रियं भासय मे कुले मातरं पद्ममालिनीम् आपासृजन्तु स्निग्धानि चिक्ले तव समे गृहे निज देवीं मातरं श्रियं भासय मे कुले आर्द्रां पुष्करणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावः आर्द्रां याकर्णीं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो महावः ताम् आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं प्रभूतं गावो दास्योऽश्वान् विन्देयं पुरुषानहम् यः शुचिप्रयतो भूत्वा जूयादाजवन्वः सूक्तां पञ्चदशर्चं च श्रीकामः सततं जपेत् पदमानने पद्मविपद्मपत्रे पदमप्रिये पद्मदलायताक्षे
विश्वप्रिये विश्वमनोनुकूले त्वदपादपदमं मयि सन्निधत्स्व पद्मानने पद्मऊरो पद्माक्षे पद्मसम्भवे तन्मे भजसि पद्माक्षी येन सौख्यं लभाम्यहम् अश्वदायी गोदायी धनदायी महाधने धनं मे जुषतां देवी सर्वकामाश्च देहि मे पुत्रपौत्रधनं धान्यं हस्तस्वास्वशरीरथं प्रजानां भवसि माता आयुष्मन्तं करोतु मे धनमग्निर्धनं वायुर्धनं सूर्यो धनं वसुः धनमिन्द्रो बृहस्पतिर्वरुणो धनमश्विनां वैनतेय सोमं पिबतु वित्रः सोमं धनस्य सोमिनो मह्यं ददातु सोमिनः न क्रोधो न च मात्सर्यन्न लोभो न शुभामतिः भवन्ति कृतपुण्यानां भक्त्या श्रेष्ठोक्तजापिनां सरसिजनिलये सरोजहस्ते धवलधरां सुगन्धमाल्यशोभे भगवति हरिवल्लभे मनोगे त्रिभुवनभूतिकरि प्रसीद मह्यम् विष्णुपत्नीं क्षमां देवीं माधवीं माधवप्रियं लक्ष्मीं प्रियसखीं भूमिं नमाम्यच्युतवल्लभाम् महालक्ष्मै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मीं प्रचोदयात् आनन्दाकर्दमाश्रीदा चिक्लेदयतु विस्तृता तिसया श्रियपुत्राश्च श्रीर्देवीर्देवतामता ऋणरोगादिदारिद्र्य पापाच्छुतवमर्त्यवा भयशोकमनस्ताप नश्यन्तो मम सर्वदा या सा पद्मासनस्था विपुलकटितटे पद्मपत्रा यथाक्षे गम्भीरावर्तनाभिस्तनभरणमिता शुभ्रवस्तोत्तरीया लक्ष्मीर्दिव्यैर्गजेन्द्रैर्मणगणखचितैः स्नापिता हेमकुम्भैः नित्यं सा पद्महस्ता वसतु मम गृहे सर्वमाङ्गल्ययुक्ता सिद्धिलक्ष्मीर्मोक्षलक्ष्मीर्जयलक्ष्मी सरस्वती श्रीलक्ष्मी वरलक्ष्मीश्च प्रसन्ना मम सर्वदा वराङ्कुशौपाशमभीतिमुद्रां करैर्वहन्तीं कमलासनस्तां बालार्ककोटिं प्रतिभां त्रिनेत्रां भजेऽहमाद्यां जगदीश्वरीताम् ॐ श्रीवर्चस्वमायुष्यमारोग्यमाविदाक्षो भवानं महीयते धनं धान्यं पशुं बहुकीर्तिलाभं शतसंवत्सरं दीर्घमायुः हरिः ओम्।